श्रीकामाख्या कवचं प्राच्यां रक्षतु मेतारा कामरूपा निवासिनी आज्ञेयां षोडशी पातु यां यां धूवती स्वयं भैरवी पातु वारुण्यां भुवनेश्वरी वायुव्यां सततं पातु चिन्नमस्ता महेश्वरी कौबेर्यां पातु मे देवी श्रीविद्याबगलामुखी ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी ऊर्ध्वं रक्षतु मे दिव्या मातङ्गीपीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा बालां श्रीभवगेहिणी त्रिपुरा भ्रूयुगे पातु शर्वाणी पातु नासिकां चक्षुषीचण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे जिह्वा जिह्वालनभीक्षणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी महाभुजा पातु सुरेश्वरी पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी उदरं पातु मे नित्यं महाविद्यामहोदरी उग्रतारामहादेवी जङ्गोरुपरिरक्षतु गुदं मुष्कं च मेड्रं च नाभिञ्च सुरसुन्दरी पादाङ्गुळी सदा पातु भवानी त्रिदक्षेश्वरी रक्तमांसास्थिमज्जादीन् पातु देवीशवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया महा महा कामाख्यापीठवासिनी भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिकादेवी सर्वोत्पातेषु सर्वदा रक्षाहीनं तु यतो स्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी